हरे कृष्णा कृष्ण कृष्ण हरे राम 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 हरे हरे कृष्ण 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 हरे राम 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 हरे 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 कृष्ण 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 हरे हरे राम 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 हरे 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 कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे हरे राम राम हरे हरे कृष्ण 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 हरे. Oh, your Chitramataji is sharing. Okay, fine. Yes, Mataji. Okay, fine. Okay. No, I was about to open only. Hello. Oh, what happened? Is it shared? Yeah, Yes. it's shared. Okay, fine. Continue, Mataji. Hare Krishna, everyone. Welcome to welcome to 700 Shloka Bhagavad Gita recitation from ISKCON Mangaluru. On this Ekadashi day, we'll start with the Mangala Charan. हरे कृष्ण माताजी. हरे कृष्ण माताजी. हरे कृष्ण माताजी. हरे कृष्ण माताजी. हरे कृष्ण. हरे कृष्ण माताजी. ये हिंदी में भी है ना? हाँ है आप बोल सकते. Who is sharing the screen, Mataji? Am I sharing the You are screen? sharing, Lalita. Sorry. No, I'm sharing, Mataji. Okay, I stopped, Mataji. Okay, you share. Yeah. I was able to see both the screen. Yeah. 1 minute, Mataji. I'll just mute everyone. Yeah, please start. Swati Dangi Mataji, please unmute yourself and start. Okay. Hare Krishna. Om Ajnanatimirandhasya Jnananjalashalaakaya Chakshurunmilitam Yena Tasmai Shri Gurave Namaha. Shri Chaitanya Manobhishtam Sthapitam Yena Bhutale Swayam Rupa Kadamayam Dadati Swapadantikam Vandeham Shri Guru Shri Uttapadakamalam Shri Gurum Vaishnavauscha Shri Rupam Sagrajatam Sagana Raghunathanvitam Tam Sajivam Sadvaitam Savadutam Parijana Sahitam Krishna Chaitanya Devam Shri Radha Krishna Padan Sagana Lalita Shri Vishakhanvitauscha He Krishna Karuna Sindhu Dinabandhu Jagatpate Gopesh Gopika Kanta Radha Kanta Namostute Tapta Kanchana Gaurangi Radhe Vrindavaneshwari Vrishabhanu Sute Devi Pranamami Hari Priye Vancha Kalpatarubhyascha Kripa Sindhubhya eva cha Patitanam Pavanebhyo Vaishnavebhyo Namo Namaha Namo Vishnu Padaya Krishna Pristhaya Bhutale Srimati Bhakti Vedanta Swamini Namine Namaste Saraswate Deve Gauravani Pracharine Nirvishesh Shunyavadi Pashyatya Deshatarine Jaya Sri Krishna Chaitanya Prabhu Nityananda Sri Advaita Gadadhar Swami Srivasadi Gaur Bhakta Vrinda Hare Krishna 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 Hare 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 Rama Rama Rama
Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama. Sri Radha Govind Temple, ISKCON Mangalore welcomes you all on this Ekadashi day. Glories to disciplic succession. Founder Acharya, His Divine Grace, A.C. Bhaktivedanta Swami Sril Prabhupada ki jai. His Holiness Jai Pataka Swami Guru Maharaj ki jai, and Temple President His Grace Namanishta Das Prabhuji ki jai. Hari Bol. Adi Shankaracharya, text 1. Gita Shastramidam Punyam Ya Pathet Prayata Puman Vishnu Padam Avapnoti Bhaya Shoka Divarjittaha. One who with devotion the Bhagavad Gita scripture, which is the bestower of all virtue, will attain to a holy abode such as Vaikuntha, the residence of Lord Vishnu, which is always free from the mundane qualities based on fear and lamentation. Hare Krishna. Text 2. गीताध्यायनशीलस्य प्राणायाम परस्य च नैव शान्तिः पापानि पूर्वजन्म कृतानि च. If one reads Bhagavad Gita very sincerely and with all seriousness, then by the grace of the Lord, the reactions of his past misdeeds will not act upon him. Hare Krishna. Text 3. Maline mochanam pumsam jalasnanam dine dine Sakrit Gitamrita Snanam Samsaramala Nashanam. One may cleanse himself daily by taking a bath in water, but if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, for him the dirt of material life is altogether vanquished. Hare Krishna. Text 4. Gita Sugita Kartavya Himanye Shastra Vistaraihi Yasvayam Padmanabhasya Mukha Padmad Vinishrita. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. One need only attentively and hear regularly and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it is not possible for them to read all the Vedic literatures. But this is not necessary. This one book, Bhagavad Gita, will suffice because it is the essence of all Vedic literature, and especially because it is spoken by the Supreme Personality of Godhead. Hare Krishna. Text 5. Bharatamrita Sarvasvam Vishnu Vaktrat Vinishritam Gita Gangodakam Pitva Punarjanmana Vidyate. By drinking the Ganges water of the Gita, the divine quintessences of the Mahabharata, emanating from the holy lotus mouth of Lord Vishnu, one will never take rebirth in the material world again. In other words, by devotionally reciting the Gita, the cycle of birth and death is terminated. Hare Krishna. Text 6. Sarvopanishado Gava Dogdha Gopala Nandanaha Partho Vatsa Sudhir Bhokta Dugdham Gitamritam Mahat. All the Upanishads are like cow, and the milker of the cow is Lord Sri Krishna, the son of Nanda. Arjuna is the calf. The beautiful nectar of the Gita is the milk, and the fortunate devotees of fine theistic intellect are the drinkers and enjoyers of that milk. Hare Krishna. Text 7. Ekam Shastram Devaki Putra Gitam Eko Devo Devaki Putra Eva Eko Mantrastasya Namani Yani Karmapyekam Tasya Devasya Seva. There need be only one holy scripture, the divine Gita sung by Lord Sri Krishna, only one worshipable Lord, Lord Sri Krishna, only one mantra, his holy names, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, and only one duty, devotional service unto that supreme worshipable Lord, Sri Krishna. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna,
कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम हरे Hare Krishna. Subramanya Bayari Prabhuji. हरे कृष्ण माता जी। Yes, Prabhuji. ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ अर्जुन विषाद योगो नाम प्रथमोऽध्यायः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामका पाण्डवश्चैव किमकुर्वत संजय। संजय उवाच 1 minute दृष्ट्वा Prabhuji. Okay. Hare Krishna Mataji, the screen is not been shared Mataji. They shared, Mataji. You have a net It's problem. not. While reading also it was coming. So it is Okay, shared. okay, Hare Krishna. Continue, Prabhuji. Okay. संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचारमुपसंगम्य राजा वचनमब्रवीत् पश्चैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता। 1 minute, Prabhuji. Mataji, Chitra Mataji, you have shared a wrong Veda based one. Mataji, you cannot see the PDF. We can see only the Veda based, Mataji. Oh, okay. No, I'm sharing PDF, but I think there's Okay. some problem. I'll reshare. Give me a minute. Yeah. You want anybody else to share? We can share. You continue, Prabhuji. No problem. अत्र शूरा महेश्वास भीमार्जुनसमायुधि युधानो विराटच्छ द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरजित् कुन्तिभोजश्च शैभश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तम नायक मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमीतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जयन् हर्षं पुरुरथ पितामहः सिंहनादं विनित्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च प्रणवानकगोमुखाः सहसैवाभिहन्यन्त सशब्दस्तुमुलोऽभवत् ततः श्वेतैर्हययुक्ते महति स्यन्धने स्थितौ माधव पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः पाञ्चजन्यं हृषीकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मो महाशङ्खं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलसदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासशिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वश पृथिवीपते सौभद्रश्च महाबाहुश्शङ्खान् दद्मुः पृथक् पृथक् सघोषोद्धार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमलोऽभ्यनुनादयन् अत व्यवस्थितान् दृष्ट्वा
धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेता निरीक्ष्येऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्ष्येऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति तत्र पश्य स्थितान् पार्थ पितरो नतः पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीं तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धून् नमस्थितान् कृपया परयाविष्टो विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेयं सजनं कृष्ण योत्सुं समुपस्थितम् ईदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसृते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विषयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्त्यकाङ्क्षितन्नो राज्यं भोगाः सुखानि च त इमेव स्थिता युद्धे प्राणं त्यक्त्वा धनानि च आचार्यः पितरः पुत्रास्तथैव च पितामहाः मातुला श्वशुरा पौत्राः शालाः सम्बन्धिनस्तथा एतन्न हन्तुमिच्छामि ज्ञतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किन्नु मही कृते निहत्य धार्तराष्ट्रान्न का प्रीतिः स्यात् जनार्दन पापमेवाश्रयो दस्मान् हत्वैतान् तथा इनः तस्मान्नर्हवयम् हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपातचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः संकरो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदतक्रियाः दोषैरेते कुलज्ञानं वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्मा कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो
भवतीत्यनुशुश्रुम अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युस्तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्तार्जुनः सांख्ये रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। हरे कृष्ण हरे कृष्ण हरे हरे कृष्ण हरे राम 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 हरे राम राम हरे राम हरे राम हरे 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 कृष्ण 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 हरे हरे राम हरे राम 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 हरे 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 राम राम हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी, चालू कीजिए। Shantakumari Mataji has to recite, no? Yeah. Yes, Shantakumari Mataji, Hare Krishna. Unmute yourself and start, Mataji. Start, Mataji. ॐ श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमत्सर्ग्यम् अकीर्तिकरमर्जुन क्लैप्यम् आस्मगमः पार्थ नैतत्त्वयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन गुरुन् हत्वा हि महानुभावान् श्रेयो भोक्तुं वैक्षमपि हलोके हत्वार्धकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैततिस्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामः तेव स्थिताः प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयसा निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नं न हि प्रपश्यामि ममापनुद्यात् यच्चोकमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धम् राज्यं सुराणामपि चाधिपत्यम्। सञ्जय उवाच एवमुक्ता हृषीकेशं गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः
तां स्थितिक्षस्व भारत इं हि न यथयं चेते पुरुषं पुरुषर्षभा समदुःखसुखं धीरं सोमृतत्वाय कल्पते नासतो विद्यते भावः न भावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्वित्ति येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहाः नित्यसोक्ताः शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युत्यस्व भारत य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं य एनमजमव्ययं कथं स पुरुषः पार्थ कं घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयं चापः न शोषयति मारुतः अच्छेद्यो यमदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्दे युद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियः पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि तथ इष्यन्ति ते व्ययां सम्भावितस्य चाकीर्तिः मरणादतिरिच्यते भयद्रणादुपरतं मंस्यन्ते त्वां महारथाः येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम् अवाच्य वादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि
एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दन बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनाम् यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः वेदवादरताः पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमन्विच्छ कृपणा फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितधीः किं प्रभाषेत किमासीत व्रजेत किम् श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टस्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमना सुखेषु विगतस्पृहः वीतरागभयक्रोधस्थितधीर्मुनिरुच्यते यः सर्वत्रानभिस्नेहस्तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः
वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते संगात् संजायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिरशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञा वायुर्नावमिवाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जाग्रति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति तद्वत्कामायं प्रविशन्ति सर्वे शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः ॐ कृष्ण हरे कृष्ण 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 हरे कृष्ण हरे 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 राम राम हरे राम हरे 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 राम हरे हरे राम हरे राम हरे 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 राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण राम कृष्ण हरे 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 राम हरे राम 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 हरे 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 कृष्ण Om Namo Mataji, can I start? Yes, Mataji. Hare Krishna. Hare Krishna. Om Namo Bhagavate Vasudevaya. अथ ओम श्री कृष्ण परमात्मने नमः। अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच ध्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च संन्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृतो कार्यते ह्यवशः कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य ययास्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते यस्त्वेन्द्रियाणि मनसा नियम्यारभते अर्जुन
कर्मेन्द्रियैः कर्मयोगः असक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर सह यज्ञाः प्रजा श्रुत्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यत्वं केशवोत्विष्टकामधुको देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यत इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायेभ्यो यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टासिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वगं पापा ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रिया रामो मोघं पार्थ स जीवति यस्मात् स्मरतिरेव स्यात् आत्मतृप्तस्य मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः कर्मणैव हि संसिद्धिः आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थासि कर्तव्यम् त्रिषु लोकेषु किञ्चिन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः उस्सीदेयुरिमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामि माः प्रजाः सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांसता सक्तः चिकीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदं जनयेत् अज्ञानं कर्मसङ्गिनां जोषये सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वेदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसः सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषो व्यवस्थितो तयोर्नवशमागच्छेत् तौ ह्यास्य परिपन्थिनो श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केयं प्रयुक्तोऽयं
పాపం చరతి పూరుషः అనిచ్చిన్నపి వార్ష్ణేయ బలాధిప నియోజితః. శ్రీభగవానువాచ కామ ఏష క్రోధ ఏష రజోగుణ సముద్భవః మహాశనో మహాపాప్మా విద్యేనమిహ వైరిణం. ధూమేనావ్రియతే వహ్నిః యథాదర్శో మలేన చ యతోల్బేనావృతో గర్భः తథా తేనేధమావృతం. ఆవృతం జ్ఞానమేతేన జ్ఞానినో నిత్యవైరిణా కామరూపేణ కౌంతేయ దుష్పూరేణానలేన చ. ఇంద్రియాణి మనోబుద్ధిః తస్యాధిష్టానముచ్యతే. ఏతైర్విమోహయత్యేష జ్ఞానమావృత్య దేహినం. తస్మాత్ త్వమింద్రియాణ్యాధౌ నియమ్య భరతర్షభ. పాప్మానం ప్రజహిహ్యేనం జ్ఞానవిజ్ఞాననాశనం. ఇంద్రియాణి పరన్యాహుః ఇంద్రియేభ్యః పరం మనః. మనసస్తు పరా బుద్ధిః యో బుద్ధేః పరతస్తు సః. ఏవం బుద్ధేః పరం బుద్ధ్వా సంస్తభ్యాత్మానమాత్మనా జహి శత్రుం మహాబాహో కామరూపం దురాసదం. ఓం తత్సత్ ఇది శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే కర్మయోగో నామ తృతీయోऽధ్యాయः. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే రామ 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 హరే హరే. శ్రీరామ రామ రామ అర్పణమస్తు. హరే కృష్ణ మాతాజీ ప్రణామాలు. మాతాజీ హరే కృష్ణ. ఓం శ్రీ పరమాత్మనే నమః. అత చతుర్థోऽధ్యాయః జ్ఞానకర్మ సన్యాస యోగః. శ్రీ భగవాన్ ఉవాచ ఇమం వివస్వతే యోగం ప్రోక్తవాన్ అహమవ్యయం వివస్వాన్ మనవే ప్రాహ మనురిక్ష్వాకవే బ్రవీత్. ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలే నేహ మహతా యోగో నష్టః పరంతప. స ఏవాయం మయా తేత్య యోగః ప్రోక్తః పురాతనః భక్తోసి మే సఖా చేతి రహస్యం హేతదుత్తమం. అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమే తద్విజానీయాం త్వమాదౌ ప్రోక్తవానతి. శ్రీ భగవాన్ ఉవాచ బహూని మే వ్యతీతాని జన్మాని తవ చార్జున తాన్యహం వేద సర్వాణి నత్వం వేత్త పరంతప. అజోపి సన్నవ్యయాత్మా భూతానామీశ్వరోపి సన్ ప్రకృతం స్వామిధిష్ఠాయ సంభవామాప్యమాయయా. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. జన్మ కర్మ చ మే దివ్యం ఏవం యో వేతి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సోర్జున. వీతరాగ భయ క్రోధ మన్మయా మామపాశ్రితాః బహువే జన్మ తపసా పోతా మద్భావమాగతాః. ఏ యథా మాం ప్రపద్యంతే తాంస్తథైవ భజామ్యహం. మమ వర్త్మానువర్తంతే మానుష్యః పార్థ సర్వసః. కాంక్షంతః కర్మణాం సిద్ధిం యజంత ఇహ దేవతాః. క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజ.
చాతుర్వర్ణ్యం మయా సృష్టం గుణకర్మ విభాగసః తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. నమాం కర్మాణి లింపంతి నమే కర్మ ఫలే స్పృహ ఇతి మాం యో విజానాతి కర్మభిర్న స బధ్యతే. ఏవం జ్ఞాత్వా కృతం కర్మ పూర్వైరపి ముముక్షుభిః కర్మ కురు కర్మైవ తస్మాత్ త్వం పూర్వైః పూర్వతరం కృతం. కిమి కర్మేతి కవయోప్యత్ర మోహితాః తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా మోక్షసే శుభాత్. కర్మణో హ్యపి బోద్ధవ్యం చ వికర్మణః అకర్మణం చ బోద్ధవ్యం గహనా కర్మణో గతిః. కర్మణ్యకర్మయః పశ్యేత్ అకర్మణి చ కర్మయః స బుద్ధిమాన్ మనుష్యేషు సయుక్తః కృత్స్న కర్మకృత్. యస్య సర్వే సమారంభాః కామ సంకల్పవర్జితాః జ్ఞానాగ్నిదగ్ధ కర్మాణం తమాహో పండితం బుధాః. త్యక్త్వా కర్మఫలాసంగం నిత్యతృప్తో నిరాశ్రయః కర్మణ్యభిప్రవృత్తోపి నైవ కించిత్ కరోతి సః. నిరాశీర్యాత చిత్తాత్మా త్యక్త్వా సర్వపరిగ్రహః శారీరం కేవలం కర్మ కుర్వన్నాప్నోతి కిల్బిషం. యదృచ్ఛలాభ సంతుష్టో ద్వంద్వాతీతో విముత్సరః సమః సిద్ధావసిద్ధౌ చ కృత్వాపి న నిబధ్యతే. గత సంగస్య ముక్తస్య జ్ఞానవస్థితచేతసః యజ్ఞాయాచరతః కర్మ సమగ్రం ప్రవిలీయతే. బ్రహ్మార్పణం బ్రహ్మహవిః బ్రహ్మాగ్నౌ బ్రాహ్మణాహుతం బ్రహ్మైవ తేన గంతవ్యం బ్రహ్మకర్మ సమాధినా. దైవమేవాపరే యజ్ఞం యోగినః పర్యుపాసతే బ్రహ్మాజ్ఞావపరే యజ్ఞం యజ్ఞనైవోపజుహ్వతి. శ్రోత్రాదీనింద్రియాణ్యన్యే సంయమాగ్నేషు జుహ్వతి శబ్దాదీన్ విషయానన్యా ఇంద్రియాగ్నిషు జుహ్వతి. సర్వాణీంద్రియకర్మాణి ప్రాణకర్మాణి చాపరే ఆత్మ సంయమ యోగగ్నౌ జుహ్వతి జ్ఞానదీపితే. ద్రవ్యయజ్ఞాస్తపోయజ్ఞా యోగయజ్ఞాస్తథాపరే సాధ్యాయజ్ఞానయజ్ఞా చ యతయః సంసితా వ్రతాః. అపానే జుహ్యతే ప్రాణం ప్రాణాపానాత్. హరే కృష్ణ మాతాజీ. సార్ మాతాజీ. ద్రవ్యయజ్ఞాస్తపోయజ్ఞ యోగయజ్ఞాస్తతాపరే స్వాధ్యాయజ్ఞానయజ్ఞశ్చ యతయః సంసృతా వ్రతాః. అపానే జుహ్యతి ప్రాణం ప్రాణే పానం తతాపరే ప్రాణాపానగతిరుద్ధ్వా ప్రాణాయామ పరాయణాః. అపరే నీతాహారః ప్రాణాన్ ప్రాణేషు జుహ్వతి సర్వేప్యేతో యజ్ఞవిదో యజ్ఞక్షపిత కల్మషాః. యజ్ఞశిష్టామృతో భుజో యాంతి బ్రహ్మ సనాతనం నాయం లోకోస్త్వయజ్ఞశ్చ కుతోన్యః కురు సత్తమా. ఏవం బహువిధా యజ్ఞ వితతా
एवं बहुविधा यज्ञा वितता ब्राह्मणो मुखे कर्मज्ञान विद्यतान् सर्वान् एवं ज्ञात्वा विमुक्षसे श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्य प्रणिप्रातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिना सत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यस्यासि पाण्डव येन भूतान्यशेषेण द्रक्ष्यास्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथा तांसि समीदोऽग्निः भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योग संसिद्धः कालनेत्मानि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परं शान्तिम् अचिरेणाधिगच्छति अज्ञश्च श्रद्धादानश्च संशयात्मा विनश्यति नायं लोकेऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्ता कर्माणं ज्ञानसिञ्चिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं हृतस्थं ज्ञानासिनात्मनः चित्वैनं संशयं योगम् आतिष्ठोतिष्ठ भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानकर्म संन्यास योगो नाम चतुर्दशोऽध्यायः यदक्षरपदभ्रष्टं मात्राहीनं यद्भवेत् तत्सर्वं क्षम्यतां देवा नारायण नमोऽस्तुते हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 राम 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 हरे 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 राम हरे राम राम हरे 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 राम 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 हरे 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 कृष्ण माता जी। ओम श्री कृष्ण परब्रह्मणे नमः। ओम श्रीमद्भगवद्गीता अधः पंचदशोऽध्यायः अधः पंचमोऽध्यायः कर्म संन्यास योगः। अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च संससि यच्चेयत्येतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्री भगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयस्करौ उभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। न्यायस्य नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगो पृथक्बाला प्रवदन्ति न पण्डिताः एकमप्यस्थितः सम्यक् उभयो विन्दते फलम्। यस्साङ्ख्ये प्राप्यते स्थानं तद्योगै अपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमयो गतः योगयुक्तो मुनिर्ब्रह्म अचिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्नन् अस्वन् गच्छन् स्वपन् श्वसन् प्रलवन् विसृजन् बृहन्
उन्मिषन् निमिषन्नपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्त इति धारयन् ब्राह्मण्याध्याय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यतेन स पापेन पद्मपत्रमिवाम्बसा कायेन मनसा बुद्ध्या कैवलैर्येरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्तात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यासस्ते सुखं वसि नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कृत्वं न कर्माणि लोकस्य सृजति प्रभु न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते न दत्ते कस्यचित्तापं न चैव सुकृतं विभु अज्ञानेनावृतं ज्ञानं तेन मुह्यति जन्तवः ज्ञाने तु तदज्ञानं येषां नाशितमात्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परं तद्बुद्धाय तदात्मानः तन्निष्ठा तत्परायणः गच्छन्तः पुनरावृत्तिं ज्ञाननिर्दुष्टकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि सुनिचैव सपाके च पण्डिताः समदर्शिनः इहैव तर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रवृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसं मूढो ब्रह्मणि स्थितः बाह्यस्पर्शेषु अकस्तात्मा असक्तात्मा विन्दत्यात्मनि सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु भ्रमते बुधः शक्नोति हैव यः सोढुं प्राक् शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं संयुक्तः स सुखी नरः योऽन्तः सुखोऽन्तरारामः तदान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतादिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः छिन्नद्वैता यतात्मानः सर्वभूतैते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुचेतेवन्तरा भ्रुवो प्राणापानौ समाकृत्वा आस्याभ्यन्तरचारिणो यतेन्द्रियं मनोबुद्धिः मुनिर्मोक्षपरायणः विगतेच्छ भयक्रोधो यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ओम तस्सृति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्म संन्यास योगो नाम पंचमोऽध्यायः अक्षरपदं कष्टं मात्रा हीनन्तु भवेत् सर्वे हरे कृष्णां कृष्णा कृत्वा कृष्ण हरे कृष्ण हरे हरे राम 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 हरे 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 कृष्णा कृष्ण हरे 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 राम हरे राम कृष्ण हरे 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 कृष्ण हरे राम हरे राम
Chapter 6. Vijaya. Raji. Hare Krishna Mataji. Hare Krishna. You can start, Mataji. Okay, Hare Krishna. Om Sri Krishna Paramatmane Namaha. Om Namo Bhagavate Vasudevaya. Adasashtodhyayah Dhyana Yogaha. Sri Bhagavan Uvacha. Anasrita Karma Balam Karyam Karma Karodiyah. Tasanyasi cha yogi cha Naniragnirna Chakriyah. Yam Sanyasamithi Prahur Yogam tam viddhi Pandava. Lakshya Sanyasta Sangalpo Yogi Bhavati Kashchana. Aruruchormuner Yogam Karma Karanamuchyate. Yogarudasya Taseva Samakaranamuchyate. Yada hinendriyarteshu na karma sonushyajyate. Sarva sankalpa sannyasi yogarudastadochyate. Uddharedatmanatmanam atmanam avasadayet. Atmaiva hyatmano bandho atmaiva ripuratmanah. Bandhuratmatmanastasya yenatmaivatmana jitah. Anatmanastu shatrute vartedatmaiva shatruvat. Jidatmana prasandasya paramatma samahitah. Shitoshna sukhadukkeshu sada manapamanayoho. Jnana vijnana triptatma kūdastu vijitendriyah. Yukta ityuchyate yogi samaloष्टाश्म काञ्चना. Sugrin mitrarutasina madhyastha desha bandhusho. Sadhushya vicha pavesho samabuddhir vishishyate. Yogi yunjita satatam atmanam rahasi stitah. Ekagi yata chittatma nirashira parigrahah. Sujo deshe pradishtapya sthiramasanamaatmanah. Natuchridam nadinijam tailajina kushotaram. Atraigagram mana kritva yada chittendriya kriyah. Upavisyasane yunjam yogamatma vishuddhaye. Samam kaya shiro grivam dharayannajalam sthirah. Sampreshya nasigagram sam dishaschana valogayan. Prashantatma vikatabe brahmachari vridesthitah. Manasamyamya machitto yukta asida matparah. Yunjanevam sadatmanam yogi niyatamanasah. Shantim nirvana paramam astamsamadhigacchati. Natyasnadastu yogosti na chaikanta manasnatah. Na chadi swapna shilasya jagrado naiva charjuna. Yuktahara viharasya yukta cheshtasya karmasu. Yukta swapnavabodhasya yogo bhavati dukkha. Yada viniyadam chittam atmannevavadishtade. Nispృహా సర్వకామోభ్యో యుక్త ఇత్యుచ్యతే తదా. యదా దీపో నివాదస్తు నేంగతే సోమభాస్మృతా. యోగినో యద చిత్తస్య యుంజతో యోగమాత్మనః. యత్రో పరమతే చిత్తం నిరుద్ధం యోగ సేవయా. యత్ర చైవాత్మనాత్మానం పశ్యన్నాత్మని తుష్యతి. సుఖమత్యంతికం యత్తద్ బుద్ధిగ్రాహ్యమతీంద్రియం. వేత్తి యత్ర న చైవాయం స్థితశ్చలతి తత్వతః. యం లబ్ధ్వా చాపరం లాభం మన్యతే నాధికం తతః. యస్మిన్ స్థితో న దుఃఖేన గురుణాపి విచాల్యతే. తం విద్యా దుఃఖ సంయోగ వియోగం యోగ సంనిధం. స నిశ్చయేన యోక్తవ్యో యోగో నిర్విణ్ణ చేదసా. సంకల్ప ప్రభవాన్ కామాస్ త్యక్త్వా సర్వాన్ శేషదః. మనసైవేంద్రియ గ్రామం వినియమ్య సమందదః. శనే శనేరూపరమే
बुद्ध्या धृति गृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्येतत् आत्मन्येव वशं नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उभैति शान्तरजसं ब्रह्मभूतमकल्मषम् युञ्जनेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईशते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि न च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजते गत्वमास्थितः सर्वदा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपमेन सर्वत्र समं पश्यति अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः कामेन मधुसूदन एतस्याहं न पश्यामि चञ्चलता स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमादी बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करं श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैरागेण च गृह्यते असंशयदात्मना योगो दुष्प्राप इति मे मतिः पश्यात्मना तु यतता शक्यो अवाप्तुमुपायतः अर्जुन उवाच अयदि श्रद्धयोपेदो योगाश्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति तच्चिन्नो भयविभ्रष्टा छिन्नाभ्रमिव नश्यति अप्रदिष्टो महाबाहो विमूढो ब्रह्मणः पदि एतन्मे संशयं कृष्ण चेतुमर्हस्य शेषतः त्वदन्य संशयस्यास्य चेत्वा न उपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतान् लोकान् उषित्वा शाश्वती समाः सुचिना श्रीमतां गेहे योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम् तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यदते च ततो भूयः संसिद्धो कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते शिवशोभिसः जिज्ञासुरभियोगस्य शब्दब्रह्मादिवर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धि ततो याति परां गतिम् तपस्विभ्यो अधिको योगी ज्ञानिभ्यो विमतो अधिकः कर्मभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन योगिनामपि सर्वेषां तद्गतेनन्तरात्मना श्रद्धवान् भजते यो मां समे युक्ततमो मतः ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे ध्यानयोगो नाम अष्टोऽध्यायः। हरे कृष्ण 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 हरे कृष्ण राम हरे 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 राम राम हरे हरे राम हरे राम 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 हरे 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 राम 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 हरे कृष्ण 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 राम राम हरे हरे। हरे कृष्ण माताजी, धन्यवाद प्रणाम।
ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्ण परमात्मने नमः। अथ सप्तमोऽध्यायः ज्ञानविज्ञानयोगः। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह गुह्योऽन्यत् ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्रकृतिरष्टधा। अपरेयामितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत्। एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽहमस्मि कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः के पौरुषं वृषु। पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसा। ओ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम्। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभा। ये चैव सात्विका भावा राजसास्तामसाश्रये मत्त एवेति तान् विद्धि न त्वं तेषु ते मयि। त्रिभिर्गुणमयी भावैः एभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी हेषा गुणमयी मम माया दुरत्यया मामेवाये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः माययापाहृतज्ञाना आसुरं भावमाश्रिताः। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभा। तेषां ज्ञानि नित्ययुक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः। उदारः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। बहूनां जन्मनामन्ते ज्ञानवाम्यां प्रपद्यते वासुदेवा सर्वमिति समहात्मासु दुर्लभः। कामैस्तैस्तैर्वृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तं तं नियममास्ताय प्रकृत्या नियता स्वया। यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेवाविदत्ताम्यहम्। सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैवाविहितान् हितान्। अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमम्। नाहं प्रकाश सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययम्। वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेद न कश्चन। इच्छाद्वेषसमुत्तेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। येषां द्वन्द्वगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः। जरामरणमोक्षाय मामाश्रित्य यतन्ति ये
ते ब्रह्म तद्विदुः कृष्णम् अध्यात्मं कर्म चाखिलम् साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। सर्वं श्रीकृष्णार्पणमस्तु। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते। हरे कृष्णा हरे कृष्ण कृष्ण हरे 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 राम हरे राम हरे राम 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 हरे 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 राम हरे हरे राम कृष्ण हरे राम हरे राम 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 हरे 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 राम कृष्ण हरे राम कृष्ण हरे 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 कृष्ण हरे राम कृष्ण राम हरे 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 Shall I take up on this? ॐ श्रीकृष्ण परमात्मने नमः। अथ अष्टमोऽध्यायः। अक्षरब्रह्मयोगः। अर्जुन उवाच किं तत् ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञं कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं नेयोऽसि नियतात्मभिः श्रीभगवान् उवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गः कर्मसङ्गितः अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृताम्बर अन्तकाले च माम् एव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मयि अर्पितमनो बुद्धिः मामे वैश्यस्य संशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुशासितारम् अणोरणीयां समनुस्मरेद्यः सर्वस्य दातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश सम्यक् सतं परं पुरुषमुपैति दिव्यं यदक्षरं वेदविदो वदन्ति विशन्ति यद्यत्तयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं सङ्ग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्याध्यायात्मनः प्राणानास्थितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् माम् अनुस्मरन् यः प्रयाति च जन्देहं स याति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आ ब्रह्मभुवना लोकाः पुनरावर्तिनो अर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तं देहोरात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वा प्रभवन्त्यहरागमे रात्र्यागमे प्रलिप्यन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यहरागमे परस्तस्मात् तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यः सर्वेषु भूतेषु नश्यत्तु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः तमाहुः परमां गतिम्
यं प्राप्य न निवर्तन्ते तद्धाम परमं मम। पुरुषः स परः पार्थ भक्त्या लभस्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं। यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ। अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्मविदो जनाः। धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिः योगी प्राप्य निवर्तते। शुक्लकृष्णे गति ह्येते जगति शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः। नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन। वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे हरे। हरे राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण हरे राम हरे राम राम हरे हरे। हरे हरे कृष्ण। ओम श्री परमात्मने नमः। अथ नवमोऽध्यायः राजविद्या राजगुह्ययोगः। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रत्यक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्ष्यावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धदाना पुरुष धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्यु संसारवर्त्मनि। मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम्। भूतभृन्न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहं। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः। भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मां तानि कर्माणि निबद्धन्ति धनञ्जय। उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरं। हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरम्। मोघाशामोघकर्माणो मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः। महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम्। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम्। अहं क्रतुरहं यज्ञः स्वधाहमहमौषधं मन्त्रोऽहमहमेवाच्यम् अहम् अग्निरहं ऋतम्। पिताहमस्य जगतो माता धाता पितामहः वेद्यं पवित्रमोङ्कार उत्सामयजुरेव च। गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुकृत् प्रभवः प्रलयः स्थानं निधानं बीजमव्ययम्। तपाम्यहम् अहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सतसः
सदसच्चाहमर्जुन त्रैविद्या मां सोमपापूतपाप यज्ञैर्विश्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अस्मिन् दिव्यान् दिवि देव भोगान् ते त्वं भूत्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मध्ये लोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् तेऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय विजन्त्यविधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातस्य वन्दिते यान्ति देवव्रता देवान् पितॄन् यान्ति पितुव्रताः भूतानि यान्ति भूतेज्य यान्ति मध्याजिनोति माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपकृतम् अश्नामि प्रयतात्मनः यत्करोषि यदस्नासि यज्जुहोषि ददाति यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदुराचारो भजते मामनन्यभाक् साधुरेव समन्तव्यः सम्यग् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिं विगच्छति कौन्तेय प्रतिजानीहि न मे भक्तप्रणश्यति मां हि पार्थव्यपाश्रित्य एते स्युपापयोनयः स्त्रियो वैश्यस्तथा शूद्राः तेऽपि यान्ति परां गतिं किं पुनर्ब्राह्मणा पुण्या भक्ता राजर्षयस्तथा अनित्यमसुखं लोकम् इमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मध्याजे मां नमस्कुरु मामे वैश्यसि त्वैवम् आत्मानं मत्परायणः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः हरे कृष्णा कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण हरे कृष्णा हरे राम राम हरे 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 कृष्ण हरे राम राम हरे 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 कृष्ण हरे कृष्णा Prabhuji, Hare Krishna. Sorry, I am unable to open my video due to mobile. No problem, no problem. ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता अथ दशमोऽध्यायः। श्री भगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुःसुरगणा प्रपन्न महर्षयः अहमादिः देवानां महर्षीणां च सर्वशः यो मां जमनादिं च वेत्ति तोकमहेश्वरम् अस्मुनः समृतेषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहा क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं च भयमेव च अहिंसा समता तुष्टिस्तपोदाने यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोक इमाः प्रजाः एतां विभूतिं योगैः च मम यो वेत्ति तत्त्वतः
सोऽविकम्पेन योगेन युज्यते नात्र संशयः। अहम सर्वस्य प्रभुः मत्तः सर्वप्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः। मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं योन्मामुपयान्ति ते। तेषामेवानुकम्पार्थम् अहमज्ञानजन्तमः नाशयाम्यत्मभावस्थो ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवाम् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्त्वामिषयस्सर्वे देवर्षिर्नारदस्तथा अचितो देवलोऽभ्यास स्वयं चैव ब्रवीष मे सर्वमेतदितं मन्ये यन्मां वदसि केशव नहि ते भगवन् व्यक्तिं विदुर्देवा न दानवाः त्वमेवात्ममनात्मानं वेत्थ त्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमान् त्वं व्याप्य तिष्ठसि कथं विद्यामहें योगिंस् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्तयोऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि श्रमतो नास्ति मे मृतम्। श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यतः पुरुषेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थिताः अहमादिश्य मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुर्ज्योतिषां रविरंशुमान् मारीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणामहं पुरोधासं च मुख्यं मां विद्धि पुरोधासं च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्धः सरसास्मस्मि सागरः महर्षीणां भृगुरहं गिरामस्मीक्षरं यज्ञानां जप यज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्रतः सिद्धानां कपिलो मुनिः उच्चैषवसमश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनुमामस्मि कामधुक् रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वर्णो यादसामुहं पितॄणामर्यमा चास्मि यमः संयमतामुहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयस्य पक्षिणां पवनः पवतामस्मि रामशस्त्रभृतामहं यशाणां मकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन
अध्यात्म विद्या विद्यानां वादः प्रबुदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षः कालो धाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यतां कीर्तिशीर्षिवार्चनारीणां स्मृतिर्मेधातिथिः क्षमा सॉरी बृहत्सां तथा सामां गायत्री छन्दसामुहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं छलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्तं सत्त्ववतामहं विष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुषुना कवि दण्डो दम्यतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यस्यानि मया भूतं चराचरम् नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एषु तुद्देशत प्रोक्तो विभूतेर्विस्तरो मया यद् यद् विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोशसम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्याहमिदं कृष्णम् एकांशेन स्थितो जगत् तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूतियोगो नाम 10मोऽध्यायः। ओम श्रीकृष्णार्पणमस्तु। हरे कृष्ण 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 हरे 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 कृष्णा कृष्ण हरे कृष्ण हरे राम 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 हरे हरे कृष्ण हरे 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 राम हरे हरे राम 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 हरे कृष्ण हरे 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 राम हरे राम राम हरे हरे अनम्यूट करो माता जी। हरे कृष्णा। आप म्यूट में हो, अनम्यूट कर लो। हरे कृष्णा। या कंटिन्यू। ओम श्री कृष्ण परब्रह्मणे नमः। अद एकादशोऽध्यायः विश्वरूप संदर्शन योगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्म संज्ञितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययौ हि भूतानां श्रुतौ विस्तरसो मया तत्त्वः कमलपत्राक्ष महात्म्यमपि चाव्ययम् एवमेतद्यथार्थत्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपमैश्वरं पुरुषोत्तम मन्यसे यदि यच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोधसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्ट ऊर्वाणि पश्याश्चर्याणि भारत यहैकस्थं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्यद्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टु मनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोज्जयायुधं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यकरं मयं देव अनन्तं विश्वतो मुखम्।
दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भाह पद्मसि सदृशी सा स्यात् भावस्तस्य महात्मनः तत्रैकस्थं जगत्कृष्णं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्त दीप्तानलार्कद्युतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययं शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिः सूर्यनेत्रं पश्यामि त्वां दीप्त हुतास्य वक्त्रं स्वतेजसा विश्वमिदं तपन्तं जाना पृथिव्यो ऋतमन्तरम्भे व्याप्तं त्वयैकेन दिशश्च सर्वा दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सुरसङ्घा विशन्ति केचिद्भीताः प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्य विश्वेश्विनो मरुतश्चोष्मश्च गन्धर्वयक्षासुरसिद्धसङ्घा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहूरुपादं बहूदरं बहुदंष्ट्राकरालं दृष्ट्वा लोकाः प्रव्यथितान्तथाहं नभस्पृशं दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं च विन्दामि शमं च विष्णो दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्घैः भीष्मो द्रोणः सूतपुत्रस्तथैव महान्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणा विशन्ति दंष्ट्राकरालानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राण्यभि उज्ज्वलन्ति यथा प्रदीप्तं ज्वलनं पतंगा विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोका सवापि वक्त्राणि समृद्धवेगाः लेलिह्यसेग्रसमानः समन्ता लोकान् समग्रान् वदनैर्ज्वलद्भिः तेजोभिरापूर्वजगत्प्रमग्रं भासस्तवोग्राः प्रतपन्ति विष्णो आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवान् उवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे
एव स्थिताः प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्य राज्यं समृद्धं मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथा अन्यानपि योधवीरान् मया हतां त्वं जहिमा व्यथिष्टा युध्यस्वते जेतासि रणे सपत्नान् संजय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं स गद्गदं भीतः प्रणम्य अर्जुन उवाच स्थाने हृषीकेश तव प्रकीर्त्य जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्च तेन न मेरन् महात्मन् गरीयसे ब्रह्मणोऽप्याधिगत्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरुस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्वा अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्छावः सार्ध सत्कृतोऽपि विहारशय्यासन भोजनेषु एकोऽधवाप्यच्युत मत्समक्षं तर्षामये त्वामहमप्रमेयं पितासि तु लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गरीयान् न त्वत्समोऽस्यभ्यधिपु कुलो कः कुतोऽन्यो लोकत्रयेऽप्य प्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीढ्यम् पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि देवसोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तव अर्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाज्यं यन्मे त्वदन्येन न दृष्टपूर्वम् न वेदयज्ञाध्ययनैर्न दानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपशिक्ष्य अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीर माते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमीदृङ्गमेदं व्यपेतभिः प्रेतमनाः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य संजय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य
वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। श्रीभगवानुवाच सुदुर्दर्शनमिदं रूपं दृष्टवानपि यन्मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन न चेज्यया शक्य एवं विधो द्रष्टुं दृष्टवानपि मां यथा भक्त्या त्वमस्य या शिक्षा अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्परमो मद्भक्तः संगवर्जितः निर्वैरः सर्वभूतेषु यः मामेति पाण्डव। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूप संदर्शन योगो नाम एकोदशाध्यायः। श्री कृष्ण परमात्मने हरे कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे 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 राम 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 हरे हरे राम राम राम। म्यूट करिए प्रभु जी, स्टार्ट करिए। हरे कृष्णा माता जी, प्रभु जी सभी को दंडवत प्रणाम। ओम नमो भगवते वासुदेवाय। ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता अथ द्वादशो अध्याय भक्ति योगः। अर्जुन उवाच एवं सतति युक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरम् अव्यक्तं तेषां ये योगवित्तमः। श्री भगवानुवाच मया वैश्मनो ये मां नित्ये युक्ता उपासते श्रद्धया पर्योपेतास् ते मे युक्ततमा मता। ये त्वक्षरम् अनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गम चिन्त्यं च कुटस्थम् अचलं ध्रुवम् संयम इन्द्रियग्रामं सर्वत्र सम्बुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रता। क्लेशोदिक्तस्ते तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गति दुर्घं देवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अनन्येनैव योगेन मां ध्यायन्तः उपासते तेषाम् अहं सर्वोद्धर्ता मृत्यु संसार सागरात् भवामि न चिरापार्थ मया वेशित चेतसाम्। मय्येव मन आधस्व मयि बुद्धेन निवस्यसि मय्येव अथ उद्धरुन्न संशय अथ चितं समाधातुं न शक्नोषि मयि स्थिरम् यभ्यास योगेन ततो मामिच्छाप्तुं धनञ्जय। अभ्यासप्य समर्थो असि मत्कर्म परमो भव मदत्मपि कर्माणि कुर्वन् सिद्धिं वाप्स्यसि। अत्वदप्यस्य शक्तोऽसि कर्तुं मदोगमाश्रितः सर्वकर्म फल त्यागान् ततः कुरु यतात्मवान्। यस्रो हि ज्ञानम् अभ्यासान् ज्ञान ध्यान व विशिष्यते ध्यानं कर्म फल त्यागश्चानन्तरम्। अदृष्टा सर्वभूतानां मैत्र करुण एव च निर्ममो निरहंकारस समदुःख सुख क्षमी। संतुष्टस्य संतत्य ये योगी यतात्मा दृढ़ निश्चय मया प्रीत मनो बुद्धिर यो मद्भक्त समे प्रिय। यस्मानो द्विजते लोको लोकानो द्विजते चया हर्षामर्ष भयो दे गैर मुक्तो यस्य च मे प्रिय। अनपेक्षस्य शुचिदक्ष उदासीनो गतव्यथ सर्वारंभ परित्यागी यो मद्भक्तः समे प्रिय। यो मे हृष्यति न दृष्टि न सोचति न कांक्षति शुभाशुभ परित्यागी भक्ति मानस समे प्रियः। समस शत्रु च मित्रे च न तथा मान अपमानयोः शीतोष्ण सुख दुखेषु
समस्त संग विवर्जिता तुल्य निंदा स्तुति मौर्णी संतुष्टो येन केनचित् अनिकेतस स्थिरमतेर भक्ति मान में प्रियो नरः ये तो धर्ममिदं यथोक्तं पर्युपासते सर्वदा नाम मत परमा भक्तोस्तीव में प्रिया। ओम तस्दिति श्रीमद्भगवद गीतासु उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्ण अर्जुन संवादे भक्ति योग नाम 12वां अध्याय। ओम श्री कृष्णार्पणमस्तु। हरे कृष्णा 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 हरे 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 राम राम हरे कृष्ण हरे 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 राम हरे राम कृष्ण राम कृष्ण राम हरे कृष्ण कृष्ण हरे हरे राम राम हरे कृष्ण हरे राम हरे हरे राम हरे हरे राम हरे हरे राम हरे राम हरे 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 ओम श्री परमात्मने नमः। श्रीमद्भगवत गीता अथ त्रयोदशोऽध्यायः। अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद् वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशवः। इदं शरीरं कौन्तेय क्षेत्रमित्यादिभिधीयते एतद्यो वेति तं प्राहुः क्षेत्रज्ञक्षेति तद्विदः। क्षेत्रज्ञ चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयो ज्ञानं यत्तज् ज्ञानं मतं मम। तत्तक्षेत्रं यच्च यादव च यदि यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतैः छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्यते। महाभूतान्यहङ्कारो बुद्धिर्व्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचरः। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। अमानित्वं मदतित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः। इन्द्रियार्थेषु वैराग्यं मनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम्। असक्तिर्न विश्वङ्गं पुत्रदार गृहादिषु नित्यं च समवित्तत्वम् इष्टानिष्टोपपत्तिषु। मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जन्म संसदि। अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतत् ज्ञानमिति प्रोक्तम् अज्ञानं यद्यतोऽन्यथा। ज्ञेयं यत् तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिरं मत्परमं ब्रह्म न सत्तन्नासदुच्यते। सर्वतः परिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभूतैव निर्गुणगुणभोक्तृ च। बहिरन्तश्च भूतानाम् अचरञ्चरमेव च सूक्ष्मता तत्त्वविज्ञेयं दूरस्थं चान्तिके च तत्। अविभक्तं च भूतेषु विभक्तमिव च स्थितम् भूतभर्त च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च। ज्योतिषामपि तज्ज्योतिस्तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम्। इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावयोपपद्यते।
प्रकृतिं पुरुषं चैव विद्यनाद उभावपि विकारांश्च गुणाश्चैव विद्धि प्रकृतिसम्भवान् कार्यकरणकर्तृत्वे हेतु प्रकृतिरच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुष प्रकृतिस्थो हि भुक्ते प्रकृति ज्ञान गुणान् कारणं गुणसङ्ख्योऽस्य सदसद्यो निजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वाथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मनः अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्त्यैव मृत्युं श्रुतिपरायणः यावच्चायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समः सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यस्तस्य विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थिरमीश्वरं न हि सत्यात्मनात्मानं तत्तो याति परां गतिम् प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्थमनुपश्यति तत् एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वा निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा स्वर्गतं सौक्ष्म्यात् आकाशन्नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येक कृत्स्नलोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अनन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु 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 हरे कृष्णा कृष्ण कृष्ण हरे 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 राम हरे राम हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम हरे राम हरे कृष्ण हरे राम हरे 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 कृष्ण हरे हरे कृष्ण कृष्ण हरे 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 राम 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 हरे 14th chapter गुणत्रय विभाग योगः श्रीभगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिं गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गे दीनोपजायन्ते प्रलयेन व्यतन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भव सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तय सम्भवन्ति या दासां ब्रह्म महद्योनि रहं बीजप्रदपिता सत्वं रजस्तम इति गुणा प्रकृतिसम्भवाः निपत्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्वं निर्मलत्वात्
प्रकाशकमनामयं सुखसङ्घेन भक्ताधि ज्ञानसङ्घेन चानक रजोरागात्मकं विद्धि तृष्णासङ्कसमुद्भवं तन्निबध्नादि कौन्तेय कर्मसङ्घेन देहिनं तमस्त्वज्ञानजनं विद्धि मोहं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्नादि भारत सत्त्वं सुखे सञ्जयति रजकर्मणि भारत ज्ञानमावृत्य दूधम प्रमादे सञ्जयत्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजसत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तथा विद्यात् विवृतिं सत्त्वमित्यत लोभप्रवृत्तिरारम्भ धर्मनाशमस्पृहा रजस्येधानि जायन्ते विवृते वरदर्शप अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येधानि जायन्ते विवृते कुरु नन्दन यथा सत्त्वे प्रवृत्ते तु प्रलयं यादि देहभृत् ततोत वितरां लोकान् मलाप्न प्रतिपद्यते रजसी प्रलयं गत्वा कर्मसङ्गीषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्म न सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहो तमस भवतो अज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसा जगन्यगुणवृत्तिस्था अतो गच्छन्ति तामसा नान्यं गुणेभ्यकर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च भरं वेदि तद्भावं सोऽधिगच्छति गुणानेधानतीथन्ति देही देह समुद्भवान् जन्म मृत्युजरा दुःखैर्विमुक्तो अमृतमश्नुते अर्जुन उवाच कैर्लिङ्गैस्त्रिगुणानेथान अधीतो भवति प्रभो किमाचारकतं चैतां स्त्रीन् गुणान् निवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव यो अवतिष्ठति निगते समदुःखसुखस्वस्थ समलोष्टास्मकाञ्चन दुल्यप्रियो धीर दुल्यन्निन्दात्मसंस्तुति मानाभमानयोस्तुल्य दुल्यो मित्रारिभश्रयोः सर्वारम्भा परित्यागी गुणाती च स उच्यते मां च यो अव्यभिचारेण भक्तियोगेन सेवते स गुणान् स मदित्वैथान् भूयाय कल्पते ब्रह्मणेहाय प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणात्रय विभागयोगो नाम चतुर्दशोऽध्यायः। हरे कृष्ण हरे कृष्ण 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 हरे कृष्ण माताजी प्रणाम। हरे कृष्ण साधुका। पंचदशोऽध्यायः पुरुषोत्तमयोगः। श्रीभगवानुवाच
ऊर्ध्वमूलमधशाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चर्थ्यं प्रसृतस्तस्य शाखा गुणः प्रबुद्धा विषयप्रबलाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके नानरूपमस्य तथोपलभ्यते नान्तो न चादिर्न न सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये ततः प्रवृत्तिः प्रसूता पुराणी निर्माणमोहाजितसङ्गदोषा आध्यात्मनित्या विनिवृत्तकामः द्वन्द्वै विमुक्ता सुखदुःखसङ्गै गच्छन्तमूढाः पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्क न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम मामेवंसो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति ये चाप्युत्क्रामतीश्वरः गृहीतैतानि संयाति वायुर्गन्धान् निवासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जनं च गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्या आत्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्य चेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्न्यो तत्तेजो विद्धि मामकम् कामविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणपानसमयुक्तः पचाम्यन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मतः स्मृतिज्ञानम् अपहनं च वेदैश्च सर्वैरहमेव वैद्यो वेदान्तकृद्वेदविदेव चाहं द्वापिमो पुरुषो लोके क्षरश्चाक्षर एव च क्षर सर्वाणि भूतानि कुटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेतु उदाहृतः यो लोकत्रयमाविश्य विभक्ताव्य ईश्वरः यस्माक्षरमतीतोऽहं ह्यक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेव सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मम सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदं मुक्तमया नघ एतत् बुद्धिमान् स्यात् कृतकृत्यश्च भारत ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योग इति पंचदशोऽध्यायः। ओम श्री कृष्ण अर्पणमस्तु। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे कृष्ण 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 हरे राम हरे हरे कृष्ण माताजी। अंजना माताजी। हरे कृष्ण। ओम श्री परमात्मने नमः। अथ षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः। श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायः
कायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दया भूत्वेष्वलोलुप्त्वम् मार्दवम् ह्रीरचापलम् तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीम् दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूत्सर्गो लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहात् गृहीत्वा सद्ग्रहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयां च प्रलयान्तामुपाश्रिताः कामोपभोगपरमाः एतावदिति निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्या येनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः हन्यिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सुदृशो मया यक्ष्ये दास्यामि मोदिष्ये इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भावितास्तब्धाः धनमानमतान्विताः यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तानहं विशतः क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्रमशुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्नाः मूढा जन्मनि माम प्राप्यैव कौन्तेय ततो यान्त्यधमां गतिं त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचार्यत्यात्मनः श्रेयः ततो याति परां गतिम् यशास्त्रविधिमुत्सृज्य वर्तते कामकारतः
न स सिद्धमवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रं प्रमाणं ते कार्यकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। श्रीकृष्णार्पणमस्तु। हरे कृष्ण कृष्ण हरे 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 राम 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 हरे हरे कृष्ण हरे हरे कृष्ण हरे कृष्ण कृष्णा हरे हरे कृष्ण राम हरे हरे राम हरे राम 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 हरे राम हरे हरे राम राम हरे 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 राम हरे राम हरे राम हरे राम राम हरे राम ओम श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः वृद्धात्रय विभाग योगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्वकी राजसी चैव तामसी चेति तां शृणु तत्त्वानुरूप सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यश्रद्धः स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणाश्चान् ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भहङ्कारसंयुक्ताः कामरागफलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिच्छयान्। आहारस्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्थपदानं तेषां भेदमिमं शृणु आयुष्सत्त्वफलारोग्यां सुखप्रीतिविवर्धनाः रस्या स्निग्धा शिरा हृद्या आहारस्वात्विकप्रियाः कट्टामलवनातुष्ठा तीक्षरूक्षविदाहिनः आहारा राजस्येष्टा दुःखशोकमयप्रदाः यातयामं गतरसं कोटिपरिशिष्टं यत् उत्तिष्ठमपि चामेद्यं भोजनं तामसप्रियम् अपलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य युज्यते इष्टव्यमेवेत्ति मनः समाधायत सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठा तं यज्ञं विद्धि राजसं विद्धिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञं पूजनं शौचमार्जवं ब्रह्मचर्यमपि अहिंसा च शारीरं तपमुच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यासनं चैव वाङ्मयं तपमुच्यते मनःप्रसाद सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते श्रद्धया परया तप्तं तपस्तः त्रिविधं नरैः अपलाकाङ्क्षिभिर्योक्तैः सात्विकं परिचक्षते तत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवम् मूढग्राहेणात्मनो यत्प्रीडया क्रियते तपः परस्योस्य धनार्थं वा तत्तामसमुदाहृतं दातव्यमिति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकश्रुतम्
यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः धीयचेत परिकृष्टं तद्धानं राजसंस्कृतम् अनेशकाले यद्दानम् अपात्रेभ्यश्च धीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देश ब्रह्मण श्रीविधः स्मृता ब्रह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादोमित्युदाहृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलं यज्ञतपक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः तद्भावे साधुभावे च तदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्चद्धपादयुज्यते यज्ञे तपसि दाने च स्थितिः तदिति चोच्यते कर्मच्चैव तदर्थीयं तदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पाद न च तत्प्रेत्य नो इह ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभागयोगो नाम सप्तदशोऽध्यायः। हरे कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे कृष्ण राम राम हरे हरे राम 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 हरे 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 कृष्ण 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 हरे हरे राम हरे कृष्ण। यस प्रभु जी, हरे कृष्णा। हरे कृष्ण माता जी। हरे कृष्ण। ओम श्री कृष्ण परब्रह्मणे नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भगवद्गीता अथ अष्टादशोऽध्यायः मोक्षसंन्यासयोगः। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च हृषीकेश पृथक् केशिनिषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणां यज्ञदान तपः कर्म न त्याज्यमिति चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमं त्यागो हि पुरुषव्याघ्रां त्रिविध संप्रकीर्तितः। यज्ञदान तपः कर्म न त्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणाम्। एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमं। नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहस्तस्य परित्यागः तामसः परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशभयत्यजेत् तत्कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव सत्याग सात्विको मतः। न द्वेष्ट्य कुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः। न हि देहभृतां शक्यं त्यक्तुं कर्मण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते। अनिष्टमिष्टं विस्सञ्जां त्रिविधं कर्मणः फलम् भवत्यत्यागीनां प्रेत्या न तु सन्न्यासिनां क्वचित्। पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानं तथा कर्तां करणं च पृथग्विधम्
వివిధాశ్చ పృథక్చేష్టాం దైవం చైవాత్ర పంచమం శరీరవాన్ మనోభిర్యత్ కర్మ ప్రారభతే నరం న్యాయం వా విపరీతం వా పంచైతే తస్య హేతవః తత్రైవం సతి కర్తారం ఆత్మానం కేవలం ద్వయం పశ్యత్యకృతి బుద్ధిత్వాత్ న స పశ్యతి దుర్మతిః యస్య నాహం కృతో భావో బుద్ధిరస్య న లిప్యతే హత్వాపి స ఇమాన్ లోకాన్ న హంతి న నిబధ్యతే జ్ఞానం జ్ఞేయం పరిజ్ఞాతాం త్రివిధా కర్మ చోదనాం కరణం కర్మ కర్తేతి త్రివిధః కర్మ సంగ్రహః జ్ఞానం కర్మ చ కర్తాయాం త్రిదైవా గుణభేదతః ప్రోచ్యతే గుణసాంఖ్యానే యథా వచ్ఛృణుతాన్యపి సర్వభూతేషు ఏనైకం భావమవ్యయమీక్షతే అవిభక్తం విభక్తేషు తజ్ఞానం విద్ధి సాత్వికం పృథక్త్వేన తు యజ్ఞానం నానాభావాన్ పృథగ్విదాన్ వేత్తి సర్వేషు భూతేషు తజ్ఞానం విద్ధి రాజసం యత్తు కృష్ణపదేకస్మిన్ కార్యే సక్తమహైతుకం అతత్వాత్తవదల్పం చ తత్తామసముదాహృతం నియతం సంగరహితం అరాగద్వేషతఃకృతం అఫలప్రేప్సునా కర్మ యత్తత్ సాత్వికముచ్యతే యత్తు కామేప్సునా కర్మ సాహంకారేణ వా పునః క్రియతే బహుళాయాసం తద్రాజసముదాహృతం అనుబంధం క్షయం హింసాం అనపేక్ష చ పౌరుషం మోహదారభ్యతే కర్మ యత్తతామసముచ్యతే ముక్తసంగో నహం వాదీ ధృత్యుత్సాహసమన్వితః సిద్ధ్యాసిద్ధోర్నిర్వికారః కర్తా సాత్విక ఉచ్యతే రాగే కర్మ ఫలప్రేప్సుః లుబ్ధో హింసాత్మకో శుచిః హర్షశోకాన్వితః కర్తా రాజసః పరికీర్తితః అయుక్తః ప్రాకృతస్తబ్ధః షటో నైష్కృతికోలసః విషాదీ దీర్ఘసూత్రీ చ కర్తా తామస ఉచ్యతే బుద్ధేర్భేదం ధృతశ్చైవ గుణతస్త్రివిధం శృణు ప్రోచ్యమానమశేషేణ పృథగ్వేన ధనంజయాం ప్రవృత్తించ నివృత్తించ కార్యాకార్యే భయాభయే బంధం మోక్షం జయో వేత్తి బుద్ధిస్తా పార్థ సాత్వికీం యయా ధర్మమధర్మం చ కార్యం చ అకార్యమేవ చ అయథావాత్ ప్రజానాతి బుద్ధిస్తా పార్థ రాజసీం అధర్మం ధర్మమితి యాం మన్యతే తమసావృతాం సర్వార్థాన్ విపరీతాన్ శాం బుద్ధిస్తా పార్థ తామసీం ధృత్యాయయా ధారయతే మనః ప్రాణేంద్రియ క్రియాం యోగేనావ్యభిచారిణ్యాం ధృతిస్తా పార్థ సాత్వికీం యయా తు ధర్మకామార్థాన్ ధృత్యా ధారయతేర్జున ప్రసంగేన ఫలాకాంక్షీం ధృతిస్తా పార్థ రాజసీం యయా స్వప్నం భయం శోకం విషాదం మదమేవ చ న విముంచతి దుర్మేధాం ధృతిస్తా పార్థ తామసీం సుఖం తిదానీం త్రివిధం శృణు మే వర్ధర్షభాం అభ్యాసాద్రమతే యత్ర దుఃఖాంతం చ నిగచ్చతి యత్తదగ్రే విషమివాం పరిణామే మృతోపమం తత్సుఖం సాత్వికం ప్రోక్తం ఆత్మబుద్ధి ప్రసాదయం విషయేంద్రియ సంయోగాత్ యత్తదగ్రే మృతోపమం పరిణామే విషమివాం సత్సుఖం రాజసంవృతం యదగ్రే చానుబంధే చాం సుఖం మోహనమాత్మనః నిద్రాలస్య ప్రమాదోత్తం తత్తామసముదాహృతం న తదస్తి పృథివ్యాం వాం
देवेषु वा पुनः तत्त्वं प्रकृतिजैर्मुक्तं यदेभिस्त्यात्रिभिर्गुणैः ब्राह्मणक्षत्रियवीशां शूद्राणां च वरन्दवां कर्माणि प्रविभक्तानि स्वभावा प्रभवैर्गुणैः शमोदमस्तपःशौचं क्षान्तिरार्जमेव ज्ञानं विज्ञानमास्तिक्यं ब्रह्मं कर्म स्वाभवजं शौर्यं तेजो दुर्दाक्ष्यं युद्धे चाप्यबलायनं दानमीश्वर भावश्च क्षात्रं कर्म स्वाभवजं कृषिगोरक्षा वाणिज्यं वैश्यं कर्म स्वाभवजं परिचर्यात्मकं कर्म शूद्रश्चापि कर्म स्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्म निरसिद्धिं यथा विन्दति तच्छृणु यतः प्रवृत्तिर्भूतानां येन सर्वमिदं तदं स्वकर्मणा तमभ्यर्च्यां सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितान् स्वभावानियतां कर्मां कुर्वान्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भ परित्यागी सर्वारम्भ हि दोषेण धूमेनाग्निरिवावृताम् असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्य सिद्धिं परमां सन्न्येसानाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तदाप्नोति निबोध मे समासेनैव कौन्तेयां निष्ठा ज्ञानस्य या परां बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषव्युधस्य च विविक्तासे विलग्वासीन् यत वाक्खाय मानसः ज्ञानयोगपरो नित्यं वैराग्यं समुपास्थितः अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममशान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या माम् अभिजानाति यावान्यश्चास्मि तत्पदां ततो मां तत्त्वतो ज्ञात्वा विशदे तदनन्तरम् सर्वकर्मण्यापि सदा कुर्वाणो मद्व्यपाश्रयाम् मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगामुपाश्रित्यां मच्चित्यादतं भवाम् मच्चित्तः सर्वदुर्गानि मत्प्रसादात् तरिष्यसि अत चेत्त्वमहङ्कारान् न श्रोष्यसि विनङ्क्षसि यदहङ्कारमास्तित्यां न योऽस्ति इति मन्यसे मिथ्यैष व्यवसायास्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेयां निबद्धस्त्वेन कर्मणां कर्तुं नेच्छसि अन्मोहात् करिष्यस्ववशोऽपि तत् ईश्वर सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयान् सर्वभूतानि यन्त्रारूढानि मायया तमेवाचरणं गच्छां सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमख्यातं गुह्य दुह्यतरं मया विमुच्यैते दशेशेन एतेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भाव मद्भक्तो मद्याजि मां नमस्कुरु मामे वैश्यसि सत्यन्ते प्रतिजाने प्रियोऽसि मे सर्वकर्मान् परित्यज्य मामेकं शरणं व्रज
अहंता सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्कायां न भक्ताय कदाचन न चाशुश्रूषवे स्वाच्यं न च मां येभ्य सूयति या इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैश्यत्य संजयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि अद्येष्यते च यैमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टः स्यामिति मे मतिः श्रद्धावान् अनसूयस्यां शृणुयादपि यो नरः सोऽपि मुक्त शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणाम् कच्चिदेताच्युतं पार्थां त्वैकाग्रेण चेतसां कच्चिदज्ञानसम्मोहः प्रणस्तस्ते धनञ्जयः अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धां तत्प्रसादं मयाच्युतां स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव संजय उवाच इत्याहं वासुदेवस्यां पार्थस्य च महात्मनः संवादमिममश्रोषम् अद्भुतं रोमहर्षणं व्यासप्रसादाच्युतवान् एतद्गुह्यमहं परं योगं योगेश्वरात् कृष्णान् साक्षात् कथयत स्वयं राजान् संसृत्यां संवादमिममद्भुतम् एष वार्जनयोः पुण्यं पुरुषामि चामुर्मुहुं तच्च संसृत्यां रूपमद्यद्भुतं हरें विस्मयो महान् राजान् पृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजोभूतिं ध्रुवानीतिन्मतिन्मम यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजोभूतिं ध्रुवानीतिन्मतिन्मम यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजोभूतिं ध्रुवानीतिन्मतिन्मम ओम तत्सद् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः श्री कृष्ण हरे कृष्ण Mataji, you are in mute, Mataji. Oh, I got muted. Okay, Hare Krishna. Hare Krishna devotees, thank you all so much. And for the next Ekadashi, kindly fill up the form and be on time before when the class starts, when the session starts, be on time so that you will be allotted the recitation. Otherwise, somebody else will take up. Okay, Hare Krishna. Okay, we all can chant Hare Krishna 3 times. Again, we can give them unmute kar lo, Mataji. Ji, Mataji. Hare Krishna, Hare Krishna, Krishna Hare Krishna, Krishna Krishna Hare Hare. Hare Rama, Hare Rama, Rama Rama, Hare Hare. Rama Hare Rama, Hare Rama, Hare Rama, Hare Rama, Rama Rama, Hare Hare Hare. Hare. Rama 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 Hare Rama Rama Hare Hare. Hare Krishna. So we'll end the meeting here. Hare Krishna, Mataji's co-host Mataji's. Thank you all so much. Hare Krishna. Well, end the meeting, Mataji. Hare Krishna.